श्रीकृष्णकर्णामृतं द्वितीयाश्वासः अभिनवनवनेतस्निग्धमापीतदुग्धं दधिकणपरिदिग्धं मुग्धमङ्गं मुरारेः दिशतु भुवनकृच्छेदितापिञ्चगुच्छिच्छवि नवसि किपिञ्चालाञ्छितं वाञ्छितं नगे यां दृष्ट्वा यमुनां पिपासुरनिशं व्यूहो गवां गाहते विद्युत्वानिति नीलकण्ठनिवहो यां द्रष्टुमुत्कण्ठते उत्तंसाय कमालपल्लवमिति छिन्दन्ति यां गोपिकाः कान्ती कालियसतनस्य पुषगा सा पावनी पातु नगे देवपायात् पयसि विमले यामुने मज्जतीनां याचन्तीनाम् अनुनयपदैः वञ्चितांशुकानि लज्जालूनैः यलसविलसैः उन्मिषत्पञ्चबाणैः गोपस्त्रीणां नयनकुसुमैः अर्चितकेशौर्नः मातः अनगतः परमनुचितं यत्कलानां पुरस्तात् अस्ताशङ्कं जठरपिठरीपूर्तये नर्तितासि तत्क्षन्तव्यं सहजसरले वत्सले वाणि कुर्यां प्रायश्चित्तं गुणगणनया गोपवेशस्य विष्णोः अङ्गुल्यग्रैः अरुणकिरणैः मुक्तसमृद्धरन्ध्रं वारं वारं वदनमरुता वेणुमा पूरयन्तं व्यत्यस्ताङ्घ्रिं विकचकमलच्छायविस्तरनेत्रं वन्दे बृन्दावनसुचरितं नन्दगोपालसूनुं मन्दं मन्दं मधुरनिनदैः वेणुमा पूरयन्तं बृन्दं बृन्दावनविगां चारयन्तं चरन्तं छन्दोभागे शतमकमुखध्वंसिनां दानवानां हन्तरं तं कथय रसने गोपकन्या भुजङ्गम् वेणीमूले विरचितगणस्यां पिल्छावचूडात् विद्युल्लेखावलयितैव स्निग्धपीताम्बरेण मामालिङ्गल्नि मरकतवनिस्तम्भगम्भीरबाहुः स्वप्ने दृष्टः तरुणतुलसीभूषणो नीलमेघः कृष्णे हृत्वा वसननिचयं कूलकुञ्जाधिरूढे मुग्धा काचिन्मुहुवनुनयैः किन्विति व्याहरन्ति सभ्रूभङ्गं सदरहसितं सत्रपं सानुरागं छायाशौरेः करतलगतान्यम्बरान्याचकर्षे अपि जनुषि परस्मिन् आत्तपुण्यो भवेयं तटभुवि यमुनायाः तादृशो वंशनालः अनुभवति ययेषः श्रीमदाभीरसूनोः अधरमणिसमीपन्यास धन्यामवस्ताम् अयि परिचिनुचेतः प्रातरं भोजनेत्रं कवरकलितचञ्चत्पिञ्छदाभिरामं वलविधुवलनीलं वल्लवीभागधेयं निखिलनिगमवल्लीमूलकन्दं मुकुन्दम् अयि मुरळिमुकुन्दस्मेरवक्तारविन्दस्वसनमधुरसज्ञे त्वां प्रणम्याद्ययाचे अधरमणिसमीपं प्राप्तवत्यां भवत्यां कथय रहसि कर्णे मद्दसां नन्दसूनु सजलजलनीलं वल्लवीकेलिलोलं श्रुतसुरतरुमूलं विद्युदुल्लासिचेलं सुररिपुकुलकालं सन्मनोबिम्बलीलं नतसुरमुनिजालं नौमि गोपालबालम् अदरबिम्बविडम्बित उद्रुमं मधुरवेणुनिनादविनोदिनं कमलकोमलकम्रमुखम्बुजं कमपि गोपकुमारमुपास्महे अधरे विनिवेश्य वंशनालं
विवराण्यस्य सलीलमङ्गुलीभिः मुहुरन्तरयन् मुहुर्विबिण्वन् मधुरं गायति माधवो वनान्ते वदने नवनीतगन्धवाहं वचने तस्करचातुरीधुरीणं नयने कुहनाश्रुमशयितः चरणे कोमलताण्डवं कुमारम् अमूलाखिलगोपगोपनार्थं यमुनारोदसी नन्दनन्दनेन दमुनावनसम्भवः पपेन किमुनासौ शरणार्थिनां शरण्यः जगदादरणीयजारभावं जलजापत्यवचो विचारगम्यं तनुतां शिवेतराणां सुरनाथोपलसुन्दरं मखो नखे या शेखरे शुचिगिरां हृदि योगभाजां पादाम्बुजे च सुलभां व्रजसुन्दरीणां सा कापि सर्वजगताम् अभिरामसीमे कामाय भवतु गोपकिशोरमूर्तिः अत्यन्तबालमतसी कुसुमप्रकाशं दिग्वाससं कनकभूषणभूषितङ्गं विश्वस्तकेशमरुणाधरमायताक्षं कृष्णं नमामि मनसा वसुदेवसूनुं हस्ताङ्घ्रिनिक्वणितकङ्कणकिङ्किणीकं मध्ये नितम्बमवलम्बितहेमसूत्रं मुक्ताकलापमुकुलीकृतकाकपक्षं वन्दामहे व्रजं वसुदेवभाग्यम् बृन्दावनद्रुमतलेषु गवां गणेषु वेदावसानसमयेषु च दृश्यते यत् तद्वेणुनादनपरं शिखिपिञ्चचूडं ब्रह्मस्मरामि कमले क्षणमभ्रनीलं व्यत्यस्तपादमवतंसितबर्हिबर्हं साचीकृताननिवेशितवेणुरन्ध्रं तेजः परमकारुणिकं पुरस्तात् प्राणप्रयाणसमये मम सन्निधत्ताम् घोषप्रघोषशमनाय मथो गुणेन मध्ये बबन्धजननी नवनीतचोरं तद्बन्धनं त्रिजगताम् उदराश्रयाणाम् आक्रोशकर्णमहो नितरां बभूवे शैवावयं न खलु तत्र विचारणीयं पञ्चाक्षरी जपपरानितरां तथापि चेतो मदीयम् अतसी कुसुमावभासं स्मेराननं स्मरति गोपवधूकिशोरम् राधा पुनातु जगदच्युतदत्तचित्ता मन्थानमाकलयति दधिरिक्तपात्रे तस्याः स्तनस्तपकचञ्चललोलदृष्टिः देवोऽपि दोघनधिया वृषभं निरुन्धन् गोधूलिधूसरितकोमलकुन्तलाग्रं गोवर्धनोद्धरणकेलिकृतप्रयासं गोपीजनस्य कुचकुङ्कुमुद्रिताङ्गं गोविन्दमिन्दुवदनं शरणं भजामः यद्रोमरन्ध्रपरिपूर्तिविदौलक्षत् वाराहजन्मनि बभूवपि समुद्रः तं नामनाथम् अरविन्ददृशं यशोदा पाणिद्वयान्तरजलैः स्नपयां बभूवे वरमोपदेशमाद्रियध्वं निगमवनेषु नितान्तचारखिन्नाः विचिनुतभवनेषु वल्लवीनाम् उपनिषदर्थम् उलूखले निबद्धम् देवकीतनयपूजनपूतः पूतनारिचरणोदकधौतः यद्यहं स्मृतधनञ्जयसूतः किं करिष्यति समे यमदूतः भासतां भवभयैकवेषजं मानसे मम मुहुर्मुहुर्मुहुः गोपवेशमुपसेत्स्व स्वयं यापि कापि रमणीयता विभोः कर्णलम्बितकदम्बमञ्जरी केसरारुणकपोलमण्डलं निर्मलं
निगमवागगोचरं नीलिमानमवलोकयामहे साचि सञ्चलितलोचनोत्पलं सामि कुड्मलित कोबलाधरं वेगवल्कित कराङ्गुलीमुखं वेणुनादरसिकं भजामहे चन्दने गरुडमण्डितध्वजे कुण्डिनेशतनयाधिरोपिता केनचित् नवतमालपल्लवश्यामलेन पुरुषेण नीयते मायातपान्ताः पतिभीमरथ्या दिगम्बर कोऽपि तमालनीलः विन्यस्तहस्तोऽपि नितम्बबिम्बे धूर्तः समाकर्षति चित्तवित्तम् अङ्गनामङ्गनामन्तरे माधवो माधवं माधवं च अन्तरेणाङ्गना इत्थमाकल्पिते मण्डले मध्यगः सञ्जगौ वेणुना देवकीनन्दनः केकिकेकादृतानेकपङ्केरुगालीनहंसवली हृद्यत हृद्यत कंसवंशटवीदाहदावानलः सञ्जगौ वेणुना देवकीनन्दनः क्वापि वीणाभिराराविणा कम्पितः क्वापि वीणाभिरा किङ्किणी नर्तितः क्वापि वीणाभिरामान्तरं गापितः सञ्जगौ वेणुना देवकीनन्दनः चारुचन्द्रावली लोचनैश्चुम्बितो गोपगोबृन्दगोपालिकावल्लभः वल्लभी बृन्दबृन्दारकः कामुकः सञ्जगौ वेणुना देवकीनन्दनः मौलिमालामिन्मत्तभृङ्गीलता भीतभीतप्रिया विभ्रमालिङ्गितः स्रस्तगोपीकुचा भोगसम्मेलितः सञ्जगौ वेणुना देवकीनन्दनः चारुचामीकराभासभामाविभुः वैजयन्तीलता वासितोरस्थलः नन्दबृन्दावने वासिता मध्यगः सञ्जगौ वेणुना देवकीनन्दनः बालिका तालिका ताललीलालया सङ्गसन्दर्शित भ्रूलता विभ्रमः गोपिका गीत दत्तावधानस्वयं सञ्जगौ वेणुना देवकीनन्दनः पारिजातं समुद्धृत्य रथवर रोपयामास भामागृगस्याङ्गणे शीतशीतीवटी यामुनीये तटे सञ्जगौ वेणुना देवकीनन्दनः अग्रे दीर्घतरोऽयम् अर्जुनतरुः तस्याग्रतो वर्त्मनि साघोषं समुपैति तत्परिसरे देशे कलिन्दात्मजा तस्याः तीर तमालकाननतले चक्रं गवां चारयन् गोपक्रीडति दर्शयिष्यति सखे पन्थानमव्याहतं गोधूलिधूसरितकोमलगोपवेशं गोपालबालकशतैः अनुगम्यमानं सायन्तने प्रतिगृहं पशुबन्धनार्थं गच्छन्तमच्युतशिशुं प्रणतोऽस्मि नित्यं निधिं लावण्यानां निखिलजगदाश्चर्यनिलयं निजावासं भासां निरवधिकनिःश्रेयसरसं सुधाधारासारं सुकृतपरिपाकं मृगदृशां प्रपद्ये माङ्गल्यं प्रथममदैवं कृतधियाम्
आताम्रपाणिकमलप्रणयप्रतोदम् आलोलारमणिकुण्डलहेमसूत्रम् आविश्रमाम्बुकणम् अम्बुदनीलमव्याति आद्यं धनञ्जयरथाभरणं मघोनघा नखनियमितकण्डूनि पाण्डवस्यन्दनास्वानि अनुदिनमभिषिञ्चन्नि अञ्जलिस्तैपयोभिः अवतु विततगात्रः स्तोत्रनिश्च्यूतमौलिः दशनविधृतरश्मिः देवकी पुण्यराशिः व्रजयुवतिसहाये यौवनोल्लासिकाये सकलशुभविलासे कुन्दमन्दारहासे निवसतु मम चित्तं तत्पदायत्तवृत्तं मुनिसरसिजबाणौ नन्दगोपालसूनौ अरण्यानीम् आर्द्रस्मितमधुरबिम्बादरसुधासरण्या सङ्क्रान्तैः सपदि मदयन्ने वेणुनिनदैः धरण्या सानन्दोत्पुलकम् उपकूलाङ्गिकमलहत् शरण्यामाद्यका सजयतु शरीरी मधुरिमां विदग्धगोपालविलासिनीनां सम्भोगचिह्नाङ्कितसर्वगात्रं पवित्रमाम्नाय गिराम् आगम्यं ब्रह्मप्रपद्ये नवनीतचोरम् अन्तर्गृहे कृष्णमवेक्ष्य बद्ध्वा कवाटं जननीं गतैका उलूखले दामनिबद्धमेनं तत्रापि दृष्ट्वा स्तिमिता बभूवे रत्नस्थले जानुचरः कुमारः सङ्क्रान्तमात्मीयमुखारविन्दम् आदातुलाभः तदाभकेनाति विलोक्य धात्री वदनं रुरोदे आनन्देन यशोदया समदनं गोपाङ्गनाभिश्चिरं साशङ्कं बलविद्विषा सकुसुमैः सिद्धैः पृथिव्याकुलं शीर्षं गोपकुमारकैः सकरुणं पौरैः जनैः सस्मितं यो दृष्टगाथ पुनातु नो मुररिपुः प्रोत्क्षिप्तगोवर्धनः उपासताम् आत्मविदः पुराणाः परं पुमांसं निहितं गुहायां वयं यशोदाशिशुबाललीला कथा सुधा सिन्धुषु लीलयामहे विक्रेतुकामा किल गोपकन्या मुरारिपादार्पितचित्तवृत्तिः दध्यातिगं मोहवशात् अवोचति गोविन्द दामोदर माधवेति उलूखलं वा यमिनां मनो वा गोपाङ्गनानां कुचकुड्मलं वा मुरारिनाम्नः कलभस्य नूनम् आलानमासीत् त्रयमेव भूमौ करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन्तं वटस्य पत्रस्य पुटेशयानं बालं मुकुन्दं मनसा स्मरामि शम्भो स्वागतमास्यतामित इतो वामेन पद्मासना क्रौञ्चारे कुशलं सुखं सुरपदे वित्तेशनो दृश्यसि इत्थं स्वप्नगतस्य कैठभजितः श्रुत्वा यशोदागिरः किं किं बालकजल्पसीति रचितं धूधूकृतं पातु नखे मातः किं यदुनाथ देहि चषकं किं तेन पातुं पयः तन्नास्त्यद्य कदास्ति वा निशि निशिका वा अन्धकारोदे आमील्याक्षुगं निशाप्युपगता देहीति मातुः मुहुः वक्षूजां सुखकर्षणोद्यतकरः कृष्णः स पुष्णातु नखे कालिन्दी पुलिनोदरेषु मुसली यावद्गतः खेलितुं तावत् कार्परिकं पयपिबहरे वर्धिष्यते ते शिखा इत्थं बालतया प्रतारणपराः श्रुत्वा यशोदागिरः पायाति नः स्वसिकां स्पृशन्नि प्रमुदितः
क्षीरेर्दपीते हरिः कैलासो नवनेतति क्षितिरियं प्राग्जद्धमृल्लोष्ठति क्षीरोदोऽपि निपीतदुग्धति लसति स्मेरे प्रफुल्ले मुखे मात्रा अजीर्णधिया दृढं चकितया नष्टास्पृष्टकयत् दूदुवत्सक जीव जीवचिरमित्युत्तावतान्नो हरिः किञ्चित् कुञ्चितलोचनस्य पिबतः पर्यायपीतस्तनं सद्यः प्रस्तुतदुग्धबिन्दुमपरं हस्तेन सम्मार्जतः मात्रैकाङ्गुलिलालितचुबुके स्मेराननस्याधरे शौरेः क्षीणकणान्विता निपतिता दन्तद्युतिः पातु नघे उत्तुङ्गस्तनमण्डलोपरि लसत्प्रालम्बमुक्तामणेः अन्तर्बिम्बितमिन्द्रनीलनिकरच्छायानुकारिद्युतेः लज्जाव्याजमुपेत्य नम्रवदना स्पष्टं मुरारेर्वपुः पश्यन्ती मुदिता मुदेस्तु भवतां लक्ष्मीः विवाहोत्सवे कृष्णेनाम्बगतेन रन्तुमधुना मृद्भक्षिता स्वेच्छया तथ्यं कृष्णक एव माह मुसली मिथ्याम्ब पश्याननं व्यादेहीति विदारिते शिशुमुखे दृष्ट्वा समस्तं जगति माता यस्य जगाम विस्मयपदं पायात् सनः केशवे स्वाती सपत्नी किल तारकाणां मुक्ताफलानां जननीति रोषाति सारोहिणी नीलमसूतरत्नं कृतास्पदं गोपवधूकुचेषु नृत्यन्तमत्यन्तविलोकनीयं कृष्णं मणिस्तम्भकृतं मृगाक्षी निरीक्ष्य साक्षादिव कृष्णमग्रे दुधाविथेने नवनीतमेकं वत्सजागृही भातमागतं जीवकृष्णशरदां शतं शतं इत्युदीर्य सुचिरं यशोदयादृश्यमानवदनं भजामहे ओष्टं जिघ्रन्नि शिशुर्तिधिया चुम्बितो वल्लवीभिः कण्ठं गृह्णन् अरुणितपदं गाढमालिङ्गितङ्गः दोष्णालज्जापदम् अभिमृशन् अङ्कमारोपितात्मा धूर्तस्वामी हरसु दुरितं दूरतो बालकृष्णः एते लक्ष्मणजानकीविरहितं मां खेदयन्त्यम्बुदा मर्माणेव च गट्टयन्त्यलममीक्रूराः कदम्बानिलाः इत्थं व्याघृतपूर्वजन्मचरितं यो राधया वीक्षितः शीर्षं सङ्कितया नः सनः सुखयतु स्वप्नाय वानो हरिः ओष्ठं च हरे बिभेमि भवता पानैर्हता पूतना कण्ठाश्लेषममुं जही दलितौ लिङ्गनेनार्जुनौ मायेहि छुरितं हिरण्यकशिपुः नीतो नखैः पञ्चताम् इत्थं वारितरात्रिकेलिरवताति लक्ष्म्यापहासाति हरिः रामो नाम बभूवहुं
तदवलासीतेति हुं तौ पितुर्वाच पञ्चवटी तटे विहरतः तामाहरद्रावणः निद्रार्थं जननी कथमिति हरिः हुङ्कारतः शृण्वतः सौमित्रे क्वधनुर्धनुर्धनुरिति व्यग्रागिरः पातु नः बालोऽपि शैलोद्धरणाग्रपाणिः नीलोऽपि नीरन्ध्रतमप्रदीपः धीरोऽपि राधानयनावबद्धो जारोऽपि संसारहरः कुतस्त्वं बालाय नीलवपुषे नवकिङ्किणीकजालाभिरामजगनाय दिगम्बराय शार्दूलदिव्यनखभूषणभूषिताय नन्दात्मजाय नवनीतमुषे नमस्ते पाणौ पायसभक्तमाहितरसं बिभ्रन्मुदा दक्षिणे सव्ये शारदचन्द्रमण्डलनिभं हय्यङ्गवीणं ददति कण्ठे कल्पितपुण्डरीकनखमप्युद्दामदीप्तिं वहन् देवो दिव्यदिगम्बरो दिशतु नः सौख्यं यशोदाशिशुः किङ्किणे किणिकिणिरवसैः अङ्गणभुविरिङ्गणैः सदाटन्तं कुङ्कुणुकुणुपदयुगलं कङ्कणकरभूषणं हरिं वन्दे संबाधे सुरभीणाम् अम्बामायासयन्तमनुयान्तीं लम्बालकमवलम्बे तं बालं तनुविलग्नजम्बालम् अञ्चितपिञ्छाचूडं सञ्जितसौजन्यवल्लवीवलयम् आधरमणिहितवेणुं बालं गोपालमणिशमवलम्बे प्रह्लादभागधेयं निगममहाद्रेर्गुहान्तराधेयं नरहरिपदविधेयं विबुधविधेयं ममानुसन्धेयं संसारे किं सारं कंसारेः चरणकमलपरिभजनं ज्योतिः कमन्धकारी यदन्धकारे अनुस्मरणम् कलशनवनीतचूरी कमलाद्रिकुमुदचन्द्रिकापूरे विहरतु नन्दकुमारे चेतो मम गोपसुन्दरी जारे कस्त्वं बालबलानुजः किमिह ते मन्मन्दिराशङ्कया युक्तं तन्नवनीतपात्रयुवरे हस्तं किमर्थं न्यसेः मातः कञ्चन वत्सकं मृगयितुं मागाविषादं क्षणाति इत्येवं वरवल्लवी प्रतिवचः कृष्णस्य पुष्णातु नगे गोपालादिरकर्दमे विहरसे विप्राध्वरे लज्जसे ब्रूषे गोकुलहुङ्कृतैः स्तुतिशतैः मौनं विगत्से विषं दास्यं गोकुल पुंश्चलीषु कुरुषे स्वाम्यं न दान्तात्मसु नाथं कृष्ण तवाङ्घ्रिपङ्कजयुगं प्रेम्नाचलं मञ्जुलं नमस्तस्मै यशोदाया दायादायास्तु तेजसे यदि राधामुखं भोजं भोजं व्यवर्धते अवताराः सन्त्वन्ये सरसिजनयनस्य सर्वतो भद्रः कृष्णादन्यः को वा प्रभवति गोपिकामुच्चै मध्ये गोकुलमण्डलं प्रतिदिशं च अम्बारोजृम्बिते प्रातर्दोहमहोत्सवे नवगणश्यामं रणन्नूपुरं
फाले बालविभूषणं कटिरनत्सत्किङ्किणीमेखलं कण्ठे व्याघ्रनखं च शैशवकला कल्याणकार्त्यं भजे सजलजलदनीलं दर्शितोदारलीलं करतलदृशशैलं वेणुनादैरसालं व्रजजनकुलपालं कामिनीकीलं कलितललितमालं नौमि गोपालबालं स्मितललितकपोलं स्निग्धसङ्गीतलोलं ललितचिकुरजालं चौर्यचातुर्यलीलं शतमखरिपुकरं शातकुम्भाभचेलं कुवलयदलनीलं नौमि गोपालबालं मुरळिनिनदलोलं मुग्धमायूरचूडं दलितदनुजजालं धन्यसौजन्यलीलं परहितनवहेलं पद्मसद्मानुकूलं नवजलधरनीलं नौमि गोपालबालं सरसगुणनिकायं सच्चिदानन्दकायं शमितसकलमायं सत्यलक्ष्मीसहायं समदमसमुदायं शान्तसर्वान्तरायं सूर्योदयजनदायं नौमि गोपालरायं लक्ष्मीकलत्रं ललिताब्जनेत्रं पूर्णेन्दुवक्त्रं पुरोहितमित्रं कारुण्यपात्रं कमनीयगात्रं वन्दे पवित्रं वसुदेवपुत्रं मदमयम् अदमयदुरगं यमुनामवतीर्य वीर्यशाली यः मम रतिम् अमरतिरस्कृतिसमनपरः सक्रियात् कृष्णगे मौलौ मायूरबर्हं मृगमदतिलकं चारुलालाटपट्टी कर्णद्युल्वीचतालीदलम् अतिमृदुलं मौक्तिकं नासिकायां हारो मन्दारमाला परिमलभरिते कौस्तुभस्योपकण्ठे पाणौ वेणुश्च यस्य व्रजयुवतीयुतका पातु पीताम्बरनगे मुरारिणावारिविहारकाले मृगीक्षणानां मुषितां सुकानां करद्वयं वा कचसंहतिर्वा प्रमीलनं वा परिधानमासीत् यासां गोपाङ्गनानां लसदसिततरलालोललीलाकटाक्षा यन्नासा चारुमुक्तमणिरुचिकरव्योमगङ्गे प्रवाहे मीनायन्ति पितासम् अतिरवसरचारुनीलकन्ता भृङ्गायन्ते यदङ्घ्रिद्वयसरसुगे पातु पीताम्बरनगा यद्वेणुश्रेणिरूपस्थितसुशिरमुखोद्गीर्णनादप्रभिन्ना येनाक्षः तत्क्षणेन त्रुटितनिजपतिप्रेमबन्धा बभूव अस्तव्यस्तालकान्तगा स्फुरदधरकुचद्वन्द्वनविप्रदेशः कामावेशप्रकर्षप्रकटितपुलकाघात् पातु पीताम्बरनगा देवक्या जठराकरे समुदितः क्रीतो गवां पालिनां नन्देन
आनकदुन्दुभेः निजसुतापण्येन पुण्यात्मना गोपालावलिमुग्धहारतरलो गोपीजनालङ्कृतिः स्तेयान्नो हृदि सन्ततं सुमधुरः गोपीन्द्रनीलो मणिः पीठे पीठनिषण्णबालकगळे तिष्ठन् स गोपालकः यन्त्रान्तस्थितदुग्धभाण्डमपकृष्य आश्चाद्यघण्टारवं वक्त्रोपान्तकृताञ्जलिः कृतशिरकम्पं पिबन्नीयः पयः पायाति आगतगोपिकानयनयोः गण्डूषपूत्करकृति यज्ञैः जिमहे धनं दजिमहे पात्रेषु नूनं वयं वृद्धान् बेजिमहे तपश्चक्रुमहे जन्मान्तरे दुश्चरं येनास्माकमभूत् अनन्यसुलभा भक्तिः भवद्वेषिणी चाणूरद्विषि भक्तकल्मषजुषि श्रेयःपुषि श्रीजुषी त्वयि प्रसन्ने मम किं गुणेन त्वय्यप्रसन्ने मम किं गुणेन रक्ते विरक्ते च वरे वधूनां निरर्थकः कुङ्कुमपत्रभङ्गः गायन्ति क्षणावधानसमये सानन्दमिन्दुप्रभा रुन्धन्त्यो निजदन्तकान्तिनिवहैः गोपाङ्गना गोकुले मत्स्यन्त्यो दधिपाणिकङ्कणजणत्कारानुकारं जवात् यावल्कद्वसनाञ्चलयमनिशं पीताम्बरो व्यात्सनः हंसालम्बितवामकुण्डलभरं मन्दोन्नतभ्रूलतं किञ्चित् कुञ्चितकोमलाधरपुटं साचिप्रसारे क्षणम् आलोलाङ्गुलिपल्लवैः मुरलिकाम् आपूरयन्तं मुदा मूले कल्पतरोः त्रिभङ्गिललितं जाने जगन्मोहनम् मल्लैः शैलेन्द्रकल्पः शिशुरितरजनैः पुष्पचापोङ्गनाभिः गोपैस्तु प्राकृतात्मा दिवि कुलिशभृता विश्वकायो प्रमेयक क्रुद्धकंसेन कालो भयचकितदृशा योगिभिः ध्येयमूर्तिः दृष्टो रङ्गावतरीहरिः अमरगणानन्दकृते पातु युष्मान् संविष्टो मणिविष्टरेङ्गतलमध्यासीन लक्ष्मीमुखे कस्तूरीतिलकं मुदा विरचयन् हर्षात्कुचौ संस्पृशन् अन्योन्यस्मितचन्द्रिकाकिसलैः आराधयन् मन्मतं गोपे गोपपरिवृतो यदुपतिः पायाज्जगन्मोहनः आकृष्टे वसनाञ्चले कुवलयश्यामा त्रपाधकृता दृष्टिः संवलिता रुचाकुचयुगे स्वर्णप्रभे श्रीमती बालः कश्चन चूतपल्लव इति प्रान्तस्मितास्य श्रियं शिष्यंस्तामथ रुक्मिणीं नतमुखीं कृष्णः स पुष्णातु नः उर्व्यां कोऽपि महीधरो लघुतरो दोर्भ्यां धृतो लीलया तेन त्वं दिवि भूतले च सततं गोवर्धनोद्धारकः त्वां त्रैलोक्यधरं मघामि कुचयोः अग्रे न तद्गण्यते किं वा केशव भाषणेन बहुना पुण्यैः यशो लभ्यते सन्ध्यावन्दनभद्रमस्तु भवते भो स्नानतुभ्यं नमे भो देवाः पितरश्च तर्पणविधौ नाहं क्षमः क्षम्यतां यत्र क्वापि निषीद्य यादवकुलोत्तंसस्य कंसद्विषः स्मारं स्मारमघं हरामि तदा मन्ये किमन्येन मे हे गोपालक हे कृपाजलनिधे
हे सिंधुकन्यापते हे कंसांतक हे गजेंद्र करुणापारीण हे माधवे हे रामानुज हे जगत्त्रय गुरो हे पुंडरीकाक्ष मां हे गोपी जननाथ पालय परं जानामि न त्वां विना कस्तूरी तिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवभौक्तिकं करतले वेणुं करे कङ्गणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठे च मुक्तावलिं गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः लोकानुन्मदयन् श्रुतिर्मुखरयन् क्षोणीरुगान् घर्षयन् शैलान् विद्रवयन् मृगान् विवशयन् गोबृन्दमानन्दयन् गोपान् सम्भ्रमयन् मुनीन् मुकुलयन् सप्तस्वरान् जृम्भयन् ओङ्कारार्थमुदीरयन् विजयते वंशी निनादशिशोः इति श्रीकृष्णकर्णामृते द्वितीयाश्वासः समाप्तये।